नमस्कारः, अहं गायत्री। भवतां सर्वेषां मम यूट्यूब् चैनल् प्रति स्वागतं व्यहरामि। ये साहित्यिकाः सन्ति ते जानन्ति यत् साहित्ये षट् सम्प्रदायाः सन्ति। तेषु षट् सम्प्रदायेषु अलङ्कारसम्प्रदायः अन्यतमः अस्ति। अलङ्कारसम्प्रदायस्य प्रवर्तकः भवति आचार्यः भामः। तर्हि मनसि प्रश्नः आगच्छति यत् अलङ्कारः नाम किम् इति पृष्टे सति उत्तरम् आगच्छति अलङ्करोति इति अलङ्कारः। अर्थात् यथा नार्यः स्वशरीरस्य शोभावर्धनार्थं हारनुपुरादि आभूषणानां प्रयोगं कुर्वन्ति, तथैव काव्यमपि स्वशरीरस्य शोभावर्धनार्थम् अलङ्कारः धरति। अयम् अलङ्कारः त्रिविधं भवति, यथा शब्दालङ्कारः, अर्थालङ्कारः एवं च उभयालङ्कारः। तर्हि अद्य वयं कुवलयानन्दग्रन्थानुसारं समासोक्तिः इति अर्थालङ्कारस्य विषये ज्ञास्यामः। तर्हि इदानीम् अहं समासोक्ति इति अर्थालङ्कारस्य लक्षणं वदिष्यामि। समासोक्तिः परिस्फूर्तिः प्रस्तुते अप्रस्तुतस्य चेत् अयम् ऐन्द्रियमुखं पश्य रक्तश्चुम्बति चन्द्रमा। तर्हि लक्षणस्य अयं भावार्थः भवति यत् यदा प्रस्तुतविषयस्य अर्थात् उपमेयस्य कथनेन अप्रस्तुतस्य अर्थात् उपमानस्य द्योतनं व्यक्तीकरणं वा भवति, तत्र समासोक्तिः अलङ्कारः भवति। इदानीं वयं लक्ष्यं पश्यामः। लक्ष्यं नाम उदाहरणं। लक्ष्येन वयं लक्ष्यं ज्ञातुं शक्नुमः। लक्ष्यं यथा अयम् ऐन्द्रियमुखं पश्य रक्तश्चुम्बति चन्द्रमा। लक्ष्यस्य अन्वयः क्रम एवं भवति यथा पश्य अयं रक्तः चन्द्रः ऐन्द्रियमुखं चुम्बति। अस्मिन् लक्ष्ये कश्चन वदति यत् पश्य अयं रक्तवर्णयुक्तः चन्द्रः ऐन्द्रियमुखं चुम्बति। ऐन्द्री नाम इन्द्रस्य पत्नी। अत्र चन्द्रः रक्तवर्णेन अस्ति, अतः चन्द्रः मदेन आसक्तः भूत्वा स्वनायिका या अस्ति तां विहाय अन्यस्य नायिकां पश्यति इति अत्र प्रस्तुतविषयः। पुनः अस्मिन् प्रस्तुतविषये अप्रस्तुतविषयः अपि व्यङ्ग्यरूपेण अस्ति। यथा वयं यदि ध्यानेन पश्यामः तर्हि चन्द्रः इति पुंलिङ्गशब्दः एवं ऐन्द्री इति स्त्रीलिङ्गशब्दः। अतः चन्द्रः इति शब्दस्य स्थाने एकस्य मदेन कामबाणेन वा आसक्तः नायकस्य ग्रहणं भवति। एवं ऐन्द्री इति अन्या नायिका इति अर्थे स्वीक्रियते। अतः अत्र अप्रस्तुतम् अर्थः एवं भवति यत् एकः मदेन आसक्तः नायकः स्वस्य नायिकां त्यक्त्वा अन्यां नायिकाम् इच्छति इति अर्थः। अतः अत्र प्रस्तुत अर्थेन अप्रस्तुत अर्थस्य अभिव्यक्तिः जायते। इत्यस्मात् कारणात् अस्मिन् लक्ष्ये समासोक्ति अलङ्कारः अस्ति। अस्तु तर्हि भवन्तः सर्वेपि समासोक्तिः अलङ्कारस्य विषये सम्यक् ज्ञातवन्तः इति अहं चिन्तयामि। धन्यवादः।